यस्तं वेद स वेदवित् अधश्च ऊर्ध्वं प्रसुतास्तस्य शाखा गुणप्रवरधा विषयप्रवालः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धेन मनुष्यलोके नरोपमस्पेह तथोपलभ्यते नन्तो न चाति न च सम्प्रतिष्ठा अस्पत्थमेनं सुविरूढमूलमसङ्गशस्त्रेण दृढेन चित्वा तथा पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवरति प्रसुता पुराणी निर्माणमोहजितसङ्गदोषा अध्यात्मनित्याभिनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञै गच्छन्ति मूढा पदमन्वयं तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धामं परमं मम ममैवांशो जीवलोके जीवभूतः सनातन मनसष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्वा पृच्वात्मतिस्परः गृहेत्वैतानि संयाति वायुगन्धानि वासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्क्रामन्तस्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति